श्री दत्त अथर्व ओम नमो भगवते दत्तात्रेयाय अवधूताय दिगंबराय विधि हरिहराय आदि तत्वाय आदि शक्तये त्वं चराचरात्मकः सर्वव्यापी सर्वसाक्षी त्वं दिक्कालातीतः त्वं द्वंद्वातीतः त्वं विश्वात्मकः त्वं विश्वाधारः विश्वेशः विश्वनाथः त्वं विश्वनाटकसूत्रधारः त्वमेव केवलं कर्तासि त्वम् अकर्तासि च नित्यं त्वम् आनन्दमयः ध्यानगम्यः त्वम् आत्मानन्दः त्वम् परमानन्दः त्वं सचिदानन्दः त्वमेव चैतन्यः चैतन्यदत्तात्रेयः ॐ चैतन्यदत्तात्रेयाय नमः त्वं भक्तवत्सलः भक्ततारकः भक्तरक्षकः दयाघनः भजनप्रियः त्वं पतितपावनः करुणाकरः भवभयहरः त्वं भक्तकारणसंभूतः अत्रिसुतः अनसूयात्मजः त्वं श्रीपादश्रीवल्लभः त्वं गाणगग्रामनिवासी श्रीमन् नृसिंहसरस्वती त्वं श्रीनृसिंहभानः अक्कलकोटनिवासी श्रीस्वामी श्रीस्वामीसमर्थः त्वं करवीरनिवासी परमसद्गुरु श्रीकृष्णसरस्वती त्वं सरस्वती त्वं स्मतृगामी श्रीगुरुदत्तः शरणागतोऽस्मि त्वां दीने आर्ते मयि दयाम् कुरु तव एकमात्रदृष्टिक्षेपः दुरितक्षयकारकः हे भगवन् वरददत्ताप्रेय मामुद्धर मामुद्धर मा इति प्रार्थयामि ॐ द्रां दत्तात्रेयाय नमः ॐ दिगम्बराय विद्महे अवधूताय धीमहि तन्नो दत्तः प्रचोदयात् इति श्रीदत्त अथर्वशीर्षम् चित्तस्थिरीकर श्रीदत्तस्तोत्रम् अनसूयात्रिसम्भूता दत्तात्रेयमहामते सर्वदेवादिदेवत्वं मम चित्तम् स्थिरीकुरु शरणागतदीनार्था तारकाखिलकारक सर्वपालकदेवत्वं मम चित्तम् स्थिरीकुरु सर्वमङ्गलमाङ्गल्य सर्वाधिव्याधिवेशज सर्वसङ्कटहारिंस्त्वम् मम चित्तं स्थिरीकुरु स्मतृगामि स्वभक्तानां कामदोरिपुनाशनः भुक्तिमुक्तिप्रदः सत्त्वं मम चित्तं स्थिरीकुरु सर्वपापक्षयकरस्तापदैन्यनिवारणः योभीष्टदः प्रभुः सत्त्वं मम चित्तम् स्थिरीकुरु य एतत्प्रयतः श्लोकपञ्चकं भगवत् कृपापात्रं भविष्यति इति श्रीपरमहंसपरिव्राजकाचार्य श्रीमद्वासुदेवानन्दसरस्वतीस्वामीकृतचित्तस्थिरीकरश्रीदत्तस्तोत्रम्